एष रेडियो नेपालः सम्प्रति समाचारः श्रूयन्ताम् प्रस्तुत्री रत्नावली शर्मा। अद्य माघ संक्रान्ति पर्व स्नानदानादि कार्याणि सम्पाद्य देशव्यापी रूपेण समायोज्यते। सूर्यः अद्यतः धनुराशिर् मकर राशिं प्रविशति इत्यतः अस्य पर्वणः अपरं नाम मकर संक्रान्तिरपि विद्यते। सौरमानानुसारेण रविः अद्यतो मासषट्कं यावत् उत्तरायणे तिष्ठति। उत्तरायणं हि यज्ञदान पूजादि शुभकर्मणां कालः इत्यतोऽपि उत्तरायणस्य प्रथमदिनत्वात् अस्य महत्वमस्ति। अस्मिन् उपलक्ष्ये श्रद्धालवो भक्तजनाः ब्राह्ममुहूर्तादेव नदी कुण्ड हृद त्रिवेण्यादि जलाशयेषु स्नानदानार्थं सम्मिलिताः सन्ति। माघ संक्रान्त्यां विशेषतो देवघाट वराह क्षेत्र ऋडी कनका स्थलेषु विपुलाः मेलाः आयोज्यन्ते। देवघाट वराह क्षेत्रयोः स्नानाय प्रतिवेशी राष्ट्रात् भारतादपि विपुलमात्रायां जनसमवायाः सम्प्राप्ताः सन्ति। अद्य गृहस्थाः प्रतिगृहं भगवतः पूजापाठौ सम्बन्धिनाम् आमन्त्रणं घृतशर्करयोर्भक्षणं सहभोजनं च विदधति इत्यतः सामाजिक सम्बन्धस्य प्रवर्धनाय च पर्वेदं महत्वपूर्णं निभाल्यते। दिवसोऽयं कतिपय समुदायै माघी पर्व नाम्ना सविशेषं हर्षोल्लासपूर्वकं समायोज्यते। बाँकी बर्दिया कैलाली कञ्चनपुर दाङ प्रभृतिषु थारू बाहुल्ययुतेषु जनपदेषु माघी पर्वोत्सवोऽयं विशेषेण समायोज्यते। विगतकालं समीक्ष्य आगामी वर्षस्य योजनां निर्माय च माघी पर्वोत्सवस्य आयोजकेन थारू समुदायेन दिवसोऽयं नववर्षस्य रूपेण मन्यते। थारू बाहुल्ययुतेषु जनपदेषु माघी पर्वोत्सवस्य उल्लासक्रमः गतदिवसतः एव वर्धमानो वर्तते। अवसरेऽस्मिन् राष्ट्रपति प्रभृतिभिः शीर्षस्थ नेतृभिः शुभकामना सन्देशाः प्रदत्ता वर्तन्ते। सन्देशे राष्ट्रपतिः रामचन्द्र पौडेलः निगदति बहुजातीय बहुभाषिक बहुसांस्कृतिक विविधतायुते नेपाली समाजे माघ संक्रान्ति पर्व सदृशै पर्वभिः नेपालीनां मध्ये बन्धुत्वं पारस्परिक मेलनं सहिष्णुतां च संस्थाप्य राष्ट्रिय एकताम् अतिरिक्तां सुदृढां विधातुं सहयोग प्राप्यते इति विश्वासं व्यनक्ति। सन्देशे राष्ट्रपतिः पौडेलः माघ संक्रान्ति पर्व सदृशानि विशिष्ट मौलिक परिचययुत यात्रा पर्वाणि समायोज्य सांस्कृतिकीं जातीयतां च विविधतां परस्परं योजयित्वा संयुक्त नेपालिनां परिचये निर्मिते सति नेपालं विश्वस्मिन् विश्वे परिचाययितुं पर्वोत्सवानां महत्वपूर्णा भूमिका भवति इति प्रतिपादयति। उपराष्ट्रपतिना रामसहाय प्रसाद यादवेन अवसरेऽस्मिन् प्रदत्ते शुभकामना सन्देशे स्वतन्त्रतां सार्वभौमिकतां भौगोलिकीं अखण्डतां राष्ट्रियैकतां स्वाधीनतां स्वाभिमानं च संस्थाप्य जनतायाः सार्वभौमाधिकारान् स्वायत्ततां सुशासनस्य अधिकारान् च आत्मसात् कृत्य देशस्य समृद्धये विकासाय सुशासनाय स्थिर शान्तये च अतिरिक्तम् अग्रेसराः क्रियाशीलाश्च भवितुं माघ संक्रान्ति पर्व सदृशैः पर्वभिः उत्प्रेरणा प्रदीयते इति विश्वासः व्यक्तोऽस्ति। अवसरेऽस्मिन् प्रधानमन्त्रिणा पुष्पकमल दाहाल प्रचण्डेन प्रदत्ते शुभकामना सन्देशे माघ संक्रान्ति पर्वणा राष्ट्रिय एकतां धार्मिक सद्भावे पारस्परिक परिचये भिन्न संस्कृतेः सम्माने च महत्वपूर्णं योगदानं प्रदीयते इति विश्वासं अभिव्यज्य नेपालः भौगोलिक रूपेण लघु सन्नपि जातीय भाषिक सांस्कृतिक विविधताभिः धनी अस्तीति चर्चयता विषयोऽयं नेपालस्यैव न अपितु मानवजातये एव गौरवस्य संयुक्त सम्पदश्च रूपेण स्थितोऽस्तीति प्रोक्तं वर्तते। अद्यैव योगेन निरोगः भवेम इति समाघोषेण नवमः राष्ट्रिय योग दिवसश्च योग सम्बद्धान् विविधान् कार्यक्रमान् आयोज्य समायोज्यमानो वर्तते। नेपाल सर्वकारेण 2077 वैक्रमाब्दस्य श्रावण मासस्य 28 दिवसे माघ मासस्य प्रथम दिवसं राष्ट्रिय योग दिवसत्वेन आयोजयितुं निर्णीतम् आसीत्। तस्मादेव दिवसात् प्रतिवर्षं योग दिवसः समायोज्यमानो वर्तते। 37+200 वैक्रमाब्दात् योग गुरुः डाक्टर हरिप्रसाद पोखरेल मानसाग्नेः नेतृत्वे योग सम्बद्ध जनैः उत्तरायणस्य प्रथम दिवसं माघ मासस्य प्रथम दिनं योग दिवसत्वेन समायोजयितुम् अभियानं प्रारब्धमासीत्।
प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः विंशतेः विधानाम् औषधानाम् उत्पादनस्य कार्यं तत्कालं प्रारब्धुं नेपाल औषध लिमिटेड संस्थानं निर्दिशति। ह्यः संस्थानस्य अध्यक्षेण यज्ञ न्यौपानेन सहितं समूहं सिंहप्रासादम् आहूय प्रधानमन्त्रिणा दाहालेन एवं निर्दिष्टम् वर्तते। विमर्शने प्रधानमन्त्री प्रचण्डः विगत समये औषध लिमिटेड संस्थानेन औषधानाम् उत्पादनस्य क्षेत्रे समुचितानि कार्याणि विहितानि आसन्। पश्चात्तनसमये कार्य विलम्बनं दृष्टम् इत्यतः नूतनरीत्या कार्यम् अग्रे वर्धयितुं निरदिशत्। विमर्शने अध्यक्षः न्यौपाने संस्थानेन 10 विधानि औषधानि उत्पाद्यमानानि सन्ति। तत्कालं 20 विधानाम् औषधानाम् उत्पादनाय आवश्यकं गृहकार्यं विधीयमानमस्तीति असूचयत्। संस्थानेन प्रदेय वित्तस्य पूर्ववद् दायित्वस्य कारणेन कार्यं प्रभावकारी सम्भूतं नास्तीति स्पष्टीकुर्वन् अध्यक्षः न्यौपाने कतिचित् प्राविधिक जनशक्तेः व्यवस्थां विधाय औषधोत्पादकानां यन्त्राणां गुणस्तरम् अभिवर्ध्य कतिचित् नूतनानि औषधोत्पादकानि यन्त्रोपकरणानि कृत्वा च उत्पादनस्य कार्यं व्यवस्थितं विधास्यते इति प्रतिबद्धतां व्यक्तवान्। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः निगदति नेपाल चीन देशौ निकटस्थौ विश्वसनीयौ च मित्रे स्तः। चीन देशीय नूतन वर्षस्य अवसरे ह्यः काष्ठमण्डपे आयोजिते कार्यक्रमे प्रधानमन्त्री प्रचण्डः शान्तिपूर्ण सहअस्तित्वस्य पञ्चशिलानां च सिद्धान्तं च आधृत्य अस्माकं सम्बन्धः प्रगाढोऽस्तीति प्रत्यपादयत्। नेपालः एकचीन सिद्धान्तं प्रति दृढोऽस्तीति भाषमाणः प्रधानमन्त्री प्रचण्डः आन्तरेषु बाह्येषु च विषयेषु सम्भूतेन परिवर्तनेन नेपाल चीन प्रतिबद्धता कस्यामपि परिस्थितौ प्रभाविता न भवतीति स्पष्टम् अकरोत्। प्रधानमन्त्री प्रचण्डः अवदत् ताइवान क्षेत्रं चीन देशस्यैव अभिन्नम् अङ्गमस्ति। ताइवान क्षेत्रस्य स्वतन्त्रतायाः सम्बन्धे नेपालस्य स्पष्ट दृष्टिकोणोऽस्तीति च उदैरयत्। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः संलग्नान्दोलनस्य शिखर सम्मेलने भागं ग्रहीतुं नेपाली प्रतिनिधिमण्डलस्य नेतृत्वं विधाय असैव माघ मासस्य 4थे दिवसे युगाण्डा देशस्य राजधानीं कम्पाला स्थानं प्रस्थास्यति। शिखर सम्मेलने प्रधानमन्त्री प्रचण्डः माघ मासस्य 5मे दिवसे संयुक्त वैश्विक समृद्धये सहयोग विस्तारः इति विषयकं प्रारम्भिकम् उपवेशं सम्बोधयिष्यति। प्रधानमन्त्री प्रचण्डः सम्मेलनस्य क्रमे विभिन्नानां राष्ट्राणां सर्वकार प्रमुखै राष्ट्राध्यक्षै उच्चपदस्थाधिकारिभिश्च सह भिन्नं मेलवार्तां करिष्यति। शिखर सम्मेलनात् प्राक् माघ मासस्य 3 4थे च दिवसयोः परराष्ट्रमन्त्री स्तरीय उपवेश भविता। परराष्ट्रमन्त्री स्तरीय उपवेशे भागं ग्रहीतुं प्रतिनिधिमण्डलस्य नेतृत्वं विदधान परराष्ट्रमन्त्री नारायण प्रकाश साउद माघ मासस्य 2 दिवसे कम्पाला स्थानं प्रस्थास्यति इति समाचारः।